व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः चलति। अद्य चतुर्थपादस्य ब्रह्मो जातौ कार्मस्ताच्छील्ये दाण्डिनायन हास्तिनायनाथर्वणिक जह्म्याशिनेय वासिनाय निभ्रौ वासिनायनि भ्रौणहत्य दैवत्य सारवैक्ष्वाक मैत्रेय हिरण्मयानि एतेषां सूत्राणां विचारः जायमानो वर्तते। तत्रादौ ब्रह्मो जातौ इति सूत्रविषये तावत् काशिकाकारः वदति यत् अत्र योग विभागः वर्तते। योग विभागः अत्र कृतः वर्तते इति पूर्वं वदति। भाष्यदृष्ट्या अयं विचारः अत्र कृतः वर्तते। ब्राह्मः इत्येतत् अपत्याधिकारेऽपि सामर्थ्यात् अपत्यात् अन्यत्रापि टेर्लोपार्थं निपात्यते। बाह्यगर्भः बाह्यम् अस्त्रम् क्षमतां ब्राह्मो गर्भः ब्राह्मम् अस्त्रं ब्राह्मं हविः ततः जातौ इति पृथक् पदं वर्तते। तेन अपत्ये इत्येव अपत्ये जातौ एव अणि ब्रह्मणष्टिलोपः न भवति। ब्रह्मणः अपत्यं ब्राह्मणः। तात्पर्यं किम्? चेत् ब्राह्मो जातो इति सामान्यतया एकमेव सूत्रं स्यात् तर्हि ब्राह्मो गर्भः ब्राह्मम् अस्त्रं ब्राह्मं हविः इति तेषां प्रयोगाणां सिद्धिः नैव स्यात्। कथमिति? अजातौ टेर्लोपाभावात् जातौ अपत्ये इत्येव जातौ अपि अपत्ये इत्येव अणि ब्राह्मणष्टिलोपः न भवति, अन्यत्र भवति। तो अत्र एवमेव अत्र ब्रह्मणः ब्राह्म इति अपत्याधिकारेऽपि सामर्थ्य यदि अपत्याधिकारः तेन अपत्याधिकारस्य सत्त्वात् अपत्याधिकारे अणि एव टिलोपः स्यात् अजातौ, अन्यत्र तु न स्यात्। किन्तु ब्राह्मः इति यदा पृथक् योगः क्रियते तदा एवं ज्ञायते यत् ब्रह्मन् शब्दात् अपत्य भिन्नार्थेपि अणि परे टेर्लोपः भवति। ब्रह्मणः अयं ब्राह्मो गर्भः ब्रह्मणः इदम् अस्त्रम् इति ब्राह्मम् अस्त्रम् ब्रह्मणः इदं हविः इति ब्राह्मं हविः। अत्र सर्वत्र
तत्र तस्सेदमिति सूत्रेण अत्र अण् प्रत्ययः ब्रह्मण शब्दात् गर्भं तत्र विशेष्यं मत्वा ब्रह्मणः इदम् इति विग्रहे अत्र अणि अनेन ब्राह्मः इति योगेन अत्र टिलोपे कृते सति ब्राह्मो गर्भः एवं ब्राह्मः अस्य ब्राह्मः हविः इत्येते प्रयोगाः सिद्ध्यन्ति। अनन्तरं तत्र अजातौ इति वर्तते। अपत्ये इत्येव तत्रापि भवति, न तु अन्यत्र। तेन अपत्यार्थे यः अण् प्रत्ययः जातौ विहितः तत्र ब्रह्मणः टिलोपः न भवति। ब्रह्मणः अपत्यं पुमान् ब्राह्मणः। अत्र ब्रह्मण शब्दात् अपत्यार्थे अणि प्रत्यय कृत स्थिति ब्राह्मण इति शब्दः निष्पद्यते। अपत्ये इत्येव किम्? अपत्यार्थे एव ब्राह्मी औषधि। तो ब्राह्मी औषधि अत्र अपत्यार्थे अत्र अण् प्रत्ययः नास्ति, अपितु तद्भिन्ने अर्थे वर्तते। अतः अत्र ब्रह्मणः इदं ब्राह्मी औषधि अत्रापि टिलोपे कृते सति ङीपि च सति ब्राह्मी औषधि भवति। टिड्डाणि सूत्रेण अत्र ङी प्रत्ययः। एवम् एतस्मिन् सूत्रे अत्र विचारः कृतः वर्तते। अधुना अत्र भाष्यग्रन्थं पश्यामः। भाष्यकारः ब्रह्मो जातो इति सूत्रे प्रथमेव कथयति। अथ किमिदं ब्राह्मस्य अजातौ अनः लोपार्थं वचनम् आहोषित नियमार्थम्। एतद् यद् वचनं ब्राह्मो जातौ इति वर्तते तत् किं ब्राह्मणस्य अजातौ ते भागस्य अयः इत्यस्य लोपार्थं ब्राह्मो जातौ इति सूत्रं वर्तते अथवा नियमार्थं। ब्रह्मण शब्दात् तद्धिते परे टिलोपश्चेत् तर्हि अजातौ एव इति नियमार्थं वा वर्तते। एवं रूपेण अत्र विकल्पद्वयं शङ्क्यते ग्रन्थकारेण अर्थात् भाष्यकारेण। कथं वा अनोलोपार्थं स्यात्, कथं वा नियमार्थम् इति प्रश्नः भवति। अर्थात् कया रीत्या अनलोपार्थम् एतत् सूत्रं स्यात्, कथं च एतत् सूत्रं नियमार्थं स्यात् इति तावत् आशंका भवति। तद्विषये भाष्यकारः कथयति यत् कथं वा तत्र यदि तावत् अपत्ये इति वर्तते। अपत्ये इत्यर्थः अपत्ये इत्यस्य अनुवृत्तिश्चेत् भवति अत्र, तर्हि एतत् सूत्रं नियमार्थं स्यात्। अर्थात् ब्रह्मणः अपत्ये अर्थे अणि टिलोपश्चेत् तर्हि अजातौ एव। तेन ब्राह्मो गर्भः इत्यादिषु स्थलेषु भवितुमर्हेत्। ब्रह्मणः अपत्यं पुमान् ब्राह्मणः इत्यत्र न स्यात्। अथ निवृत्तं ततो लोपार्थं, लोपार्थं तत्र निवृत्तं भवति। किं तात्पर्यम् एतस्य भाष्यग्रन्थस्य इति विषये कैयटः कथयति। ब्राह्म शब्दः अपत्ये अनपत्ये च इष्यते। ब्राह्मो नारदः, ब्राह्मो मुहूर्तः, ब्राह्मः स्थालीपाकः। जातौ तु अपत्ये ब्राह्मणः इतिष्यते, अनपत्ये तु जातौ ब्राह्मी औषधि इत्यपि भवति। अत्र टिलेपः इष्यते। तो एतच्च यथाभिधानं न सिद्ध्यति इति कृत्वा अयं प्रश्नः अथ किमिदं ब्राह्मस्य अजातौ अनः लोपार्थं वचनम् आहोषित नियमार्थम् इति।
अत्र यदि तावत् इति प्रतीकमादाय अत्र भाष्यकारः कथयति यदि तावत् अपत्ये इति वर्तते तो नियमार्थम् अत्र एतस्तात्पर्यं भवति ब्रह्मणः अपत्यम् इति विग्रहे यदा अण् प्रत्ययः भवति ब्रह्मन् अ इति भवति अत्र भासंज्ञापि स्यात् तेन अलोपो न इति आकारलोपः स्यात् किन्तु तस्य लोपः न भवितुमर्हति कथमिति न संयोगात् भवन्तात् इति सूत्रेण तस्य प्रतिषेधः स्यात् न स्थतिते इत्यनेनापि टिलोपः प्राप्तुं वर्तते किन्तु अनः अत्र पूर्वसूत्रेण अत्र प्रकृतिभावः स्यात् अत्र प्रकृतिभाव विधायकं सूत्रं वर्तते वा अन् इति अन्नन्तम् अणि प्रकृत्या स्यात् अन् इति सूत्रेण अत्र प्रकृतिभावः स्यात् अथ च न पूर्वोपत्ते वर्मणः इत्यनेन तस्य निषेधोऽपि स्यात् ततः टिलोपे प्राप्ते अत्र नियमार्थम् एतत् सूत्रं भवति अजातौ एव अपत्ये टिलोपः भवति तेन ब्राह्मणो नार्दः इति भवति जातौ अपत्ये न भवति तेन ब्राह्मण इति शब्दः सिद्ध्यति एवं अपत्ये सिद्ध्यति व्यवस्था अनपत्ये तु अनिति प्रकृतिभावात् ब्राह्म शब्दः न सिद्ध्यति एतदर्थम् अत्र क्रियते अथ निवृत्तम् इत्यस्य किं तात्पर्यम् अथ निवृत्तं ततो लोपार्थम् अपत्य ग्रहणे निवृत्ते विधि नियम संभवे विधिरेव ज्यायान् इति नियमस्य सत्वात् अनपत्ये तत्र अर्थे अत्र अन इति प्रकृति भावे प्राप्ते अजातो टिलोपार्थम अत्र निपातनं भवति तत्र ब्राह्मो मुहूर्तः ब्राह्मः स्थालीपाकः एतेषां सिद्धि जाते किन्तु ब्राह्मी औषधे तत्सिद्धि न स्यात् कथमिति अत्र जातौ एव अण् प्रत्ययः वर्तते अपत्ये जातौ ब्राह्मणः इति न सिद्ध्यति न पूर्वोपत्ये वर्मणः इति प्रकृतिभावस्य प्रतिषेधात् फलतः अत्र टिलोपार्थम् अयम् आरम्भः वर्तते इति रूपेण तत्र समाधानम् अत्र प्रस्तुतं कैयटेनापि भाष्यदृशा एतस्य सर्वस्य प्रश्नस्य विषये स्वीयम् उत्तरं वदति भाष्यकारः ब्राह्मस्य अजातौ लोपार्थं वचनं क्रियते अपत्ये इति निवृत्तम् अपत्ये इत्यस्य निवृत्तिर्भवति अजातौ लोपार्थम् एतद् वचनं क्रियते तत्र पुनः अर्थवार्तिक ग्रन्थः तत्र अप्राप्त विधाने प्राप्त प्रतिषेधः तत्र अप्राप्तस्य टिलोपस्य विधाने प्राप्तस्य प्रतिषेधः वक्तव्यः तेन प्राप्तस्य प्रतिषेधः कुत्र जातौ तेन ब्राह्मणः यत्र टिलोपोऽपि न भवति इत्यर्थः उच्यते तत्र तु आवश्यकता नास्ति तथा कथनस्य कथं परियुदास सामर्थ्यात् न वा वक्तव्यः किं कारणं परियुदास सामर्थ्यात् परियुदासः अत्र भविष्यति अजातो इत्र यहाँ न वर्तते सः अत्र परियुदासार्थे जाति भिन्ने जाति सदृशे एवं रूपेण तत्र अस्त्यन्यत् परियुदासे प्रयोजनम् उच्यते अत्र परियुदासस्य एवं भूतं प्रयोजनं नास्ति जाति सदृशे जाति भिन्ने परे अत्र टिलोपः न भवति तर्हि किं वर्तते या जातिश्च नापत्यम् अर्थात या जातिः अत्र गृहीते तत्र आपत्य रूपेण न भवेत् यथा ब्राह्मी औषधि तत्र जातिस्तु वर्तते किन्तु इयं जातिः अपत्यं नास्ति इति कृत्वा अत्र ब्राह्मी औषधि इति भवति ब्रह्मणः इयं ब्राह्मी एवं रूपेण एतस्य स्वरूपं जायते अत्र टिलोपस्य तत्र टिलो भवति टिलोपस्य निषेधः न भवति इत्यर्थः अग्रे पुनः तत्र आक्षेपः भवति न वै अत्र इष्यते
अर्थात अजातो इति पर्युदासः नैव इष्यते, अनिष्टं च प्राप्नोति, इष्टं च न सिद्ध्यति। अत्र अनिष्टमपि प्राप्नुयात्, इष्टस्य सिद्धिरपि न भवेत् इति कृत्वा अजातो इत्यत्र पर्युदासः नास्ति इति वदति। तद उच्यते अनिष्टं च प्राप्नोति, इष्टं च न सिद्ध्यति। ब्राह्मणी औषधि इति अनिष्टं प्राप्नुयात् टिलोपाभावे, अजातो इति पर्युदासात् इष्टं च न सिद्ध्यति, ब्राह्मण इत्यस्य सिद्धि न स्यात् टिलोपस्य सत्त्वात्। एतदर्थम् अत्र तथा भूतः यत्नः करणीयः एवं उच्यते। किं करणीयं तर्हि? एवं तर्हि अनुवर्तते अपत्ये। यदा एवम् अस्ति तर्हि अपत्ये इत्यस्य अत्र अनुवृत्ति कार्या। नात्रापत्ये इत्यनेन निपातनम् अभिसम्बध्यते। ब्राह्मो इति निपात्यते, अपत्ये अजातो इति। अर्थात् अत्र अपत्ये इत्यस्य सम्बन्धः तु भवति, किन्तु निपातनं न अभिसम्बध्यते। अत्र निपातनं न भवति। यथा ब्राह्मः इति निपात्यते, अपत्ये अजातो इति तन्न। किं तर्हि प्रतिषेधः अभिसम्बध्यते, प्रतिषेधस्य अत्र सम्बन्धः भवति। अर्थात जाति भिन्ने अर्थे अत्र ब्राह्म इति यत् निपात्यते तत्र टिलोपः जायते इत्यर्थः। अपत्ये जातौ न, अपत्ये विषये जातौ टिलोपः न भवति, तेन ब्राह्मण इत्यस्य सिद्धिर्जायते। एवं रूपेण एतत् सूत्रस्य विचारः अतीव शोभनतया अत्र विहितः। यद्यपि अत्र तथा भूतः यः विचारः जातः, अत्र भाष्यकारेण तो योग विभागस्य चर्चा नैव कृता। तर्हि योग विभागस्य चर्चां कथं कृतवान् अत्र काशिकाकारः, तद्विषये उच्यते। काशिकाकारस्य यत् कथनं तत् कैयटदृष्ट्या वर्तते। कैयटः कथयति यदा अपत्ये इत्यस्य अनुवृत्तिर्भवति तर्हि अत्र ब्राह्मो जातो इत्यत्र सूत्रे योग विभागः क्रियते। अपत्ये अर्थे ब्रह्मन् शब्दात् अणिपरे अजातौ टेर् लोपः भवति, तेन ब्राह्मम् इति जायते। तत्र ब्राह्म सामर्थ्यात् अपत्ये इत्यस्य अत्र सम्बन्धः न जायते, तेन अपत्ये टिलोपः सिद्धः भवति। तेन अनपत्ये सर्वत्र जातौ अदातौ च ब्राह्म इत्यस्य निपातनं जायते। अपत्येपि ब्राह्मो नारद इत्यत्र परत्वात् ब्राह्म इत्यनेन टिलोपः भवति। ब्राह्म इत्यनेन तत्र योगेन। ततः अजातो इति उच्यते। तत्र अपत्यस्य अत्र सम्बन्धः भवति सम्यक्तया। तेन अयम् अर्थः भवति अपत्ये जातौ ब्राह्मण शब्दे टिलोपो न भवति। अजातौ इत्यत्र पर्युदासः नास्ति, अपितु प्रसज्य प्रतिषेधः वर्तते। यतो हि अत्र यन्नै वर्तते तस्य सम्बन्धः भवति क्रियायां वर्तते। तो भवति क्रिया सम्बद्धः यत्र न भवति तत्र प्रसज्य प्रतिषेधः जायते इति अनया रीत्या एतस्य सम्पूर्णस्य कार्यसिद्धिर्भवति। तत्र कैयटः भाष्यतात्पर्यं सम्यक् अत्र उक्तवान्। अत्र भाष्यकारस्य समर्थनं कैयटस्य समर्थनम् उद्योतकारोऽपि तथैव करोति। अतः उद्योतकारः अत्र किमपि अतिरिक्तं नोक्तवान्। अग्रे तावत् सूत्रं भवति कार्मस्ताच्छील्ये। कार्मस्ताच्छील्ये इति सूत्रविषये काशिकाकारः वदति कर्मः इत्ताच्छील्ये टिलोपः निपात्यते। कर्मणः अयं कर्मः, अतः ताच्छील्ये अर्थे अत्र टिलोपः भवति। कर्मशीलः कार्यः, शीलम् इत्यत्र छत्रादिभ्यो इत्यत्र न प्रत्ययः।
कर्मशीलः कर्मः अत्र कर्म शब्दात् छत्रादिभ्यो इति सूत्र न प्रत्यय कृते सति कर्मः इति रूपं निष्पद्यते। तत्र टिलोपः भवति। कर्मः इति ताच्छील्ये टिलोपः निपात्यते। प्रश्नः तत्र उत्पद्यते यद्देवं किमर्थं न स्तद्यते इत्येव टिलोपः सिद्धः। अर्थात् एतत् सूत्रस्य आवश्यकता वर्तते। अत्र ण प्रत्यय कृते सति छत्रादिभ्यो इति सूत्रेण ण प्रत्ययः क्रियते। अनन्तरम् अत्र वृद्धौ सत्यां कर्मः इति रूपं निष्पद्यते। तैते शशमादे इति सूत्रेण अत्र आदिवृद्धिर्भवति। तेन कर्मः इति रूपं निष्पद्यते टिलोपे सति। अत्र प्रश्नः यः जातः कि यदा अनेन टिलोपः निपातनात् क्रियते एतस्य कथनस्य का आवश्यकता? न स्तद्यते इति सूत्रेणैव अत्र टिलोपः सिद्धः। उच्यते भवतः कथनम् उचितं, किन्तु ज्ञापकार्थः तु एतः। ज्ञापकार्थः अयं वर्तते। एतद् ज्ञापयति ताच्छीलकेणे अणकृतानि भवन्ति। ताच्छीलके अर्थेणे प्रत्यय कृते सति अणम् उद्दिश्य यानि कार्याणि भवन्ति तानि णेपि भवन्ति इत्यर्थः। तेन चोर शब्दात् ण प्रत्यय कृते टिड्ढाण इति ङि तपसः शब्दात् अत्रापि भिन्नार्थे अणि कृते अत्रापि णिच् भवति ङीप् भवति इति रूपेण तत्र सिद्धम्। ताच्छील्ये इति किम्? कर्मणः इदं कर्मणम् अत्र इदमर्थे वर्तते, न ताच्छील्यार्थे। अत्र एवं विचारः काशिका ग्रन्थे समागतः। भाष्य ग्रन्थे तावत् किं वर्तते पश्यामस्तावत्। भाष्यकारः प्रथमैव एतस् सूत्रस्य प्रत्याख्यानाय स्वीयं तत्र विचारं प्रस्तौति। किमर्थम् इदमुच्यते? न तस्ते इत्येव सिद्धम्। अर्थात न तस्ते सूत्रेण टिलोपे सति कर्म शब्द सिद्ध स्यात्। अत्र कर्मस्ताच्छील्ये इति सूत्रस्य का आवश्यकता? यत् टिलोपार्थम् एतत् सूत्रं कृतं वर्तते तदा उच्यते न सिद्ध्यते। अनिति सूत्रेण अणि कृते अत्र प्रकृतिभावः स्यात्। तेन कर्मणः इत्येव स्वरूपं भवेत्, न तु कर्मः। एवं अत्र विचारः अत्र अग्रे तावत् भवति। अणि इत्युच्यते णश्चायम्। भवतः कथनं वर्तते अणि प्रत्यये परे टिलोपः भवति न स्तद्यते इति सूत्रेण, किन्तु अत्र तु अणि प्रत्ययः नास्ति, अत्र तु ण प्रत्ययः। अणि इति अणि प्रकृतिभावं विदधाति। अत्र तु ण इत्येव। अणि इत्युच्यते णश्चायम्। तदा उच्यते एवं तर्हि सिद्धे सति यन्निपातनं करोति तद् ज्ञापयति आचार्यः। ताच्छीलके अणकृतानि भवन्ति। ताच्छीलके णेपि अणकृतानि भवन्ति इत्यर्थः। ताच्छीलके अर्थे तत्र तो ताच्छीलके अर्थे यदा णे प्रत्ययः भवति तदा तत्र अणेपि अणवद्भावः भवति, तेन अणिकृते भवति। ताच्छीलके अणकृतानि णेपि भवन्ति इत्यर्थः। अणकृतानि अर्थात् अणं निमित्तीकृत्य ये यानि यानि कार्याणि प्राप्नुवन्ति तन्तानि सर्वाणि णे परेपि भवन्ति इत्यर्थः। प्रश्नः भवति किम् एतस्य ज्ञापने प्रयोजनम्? उच्यते चौरी तापसी इत्यत्र अनन्तात् इति ईकारः अत्र सिद्धः भवति। अत्र अतएव अत्र तथा क्रियते। चौरी तापसी इति अनन्तात्
इति ईकारः सिद्धः भवति। भाष्ये तत्सूत्रे प्रतिपादितं वर्तते। अग्रे तावत् सूत्रम् अस्ति, बृहत् सूत्रम्। दाण्डिनायन हास्तिनायनाथर्वणिक जैम्याशिनेय वासिनायनि भ्रौणहत्य धैवत्य सार वैक्ष्वाक मैत्रेय हिरण्मयानि। कः अर्थः एतस्य सूत्रस्य? तावत् काशिकाग्रन्थम् अत्र काशिकाग्रन्थानुसारेण अत्र विधानम् अत्र क्रियते। तत्र किमस्ति? तत्र एतस्य अर्थं वदति काशिकाकारः। दाण्डिनायन हास्तिनायन आथर्वणिक जहिमाशिनेय वासिनायनि भ्रौणहत्य दैवत्य सारव ऐक्ष्वाक मैत्रेय हिरण्मय एतेषां निपातनम् अत्र भवति। एवं रूपेण निपातनार्थम् एते शब्दाः अत्र उक्ताः वर्तन्ते। तत्र तावत् क्रमशः एतेषां निपातन विषये चिन्तयति अत्र काशिकाकारः। सः कथयति दण्डिन शब्दात् हस्तिन शब्दात्। अत्र नडादिषु पाठात् अत्र नडादिभ्यः अत्र फक् प्रत्ययः भवति। तयोः आयन आदेशः परतः अत्र प्रकृतिभावः भवति। दण्डिन इत्यत्र हस्तिन इत्यनेन दाण्डिनायन हास्तिनायन इति भवति। तत्र टिलोपः न भवति। अर्थात् अत्र निपातनं यद् भवति तत् टिलोपार्थमेव निपातनात् भवति। तत् निपातनात् एतत् कथितं वर्तते। अर्थात् अत्र प्रकृतिभावः निपातनात् भवति, टिलोपस्य अभावः भवति। केचित्तु हस्तिन इति नडादिश न पठ्यते इति वदन्ति। तेषाम् अतएव निपातनात् फग् आदेशः तेन हास्तिनायन इति भवति इत्यपि वदन्ति। दण्डिनः पत्यं दाण्डिनायनः, हस्तिनः पत्यं हास्तिनायनः इति प्रयोगस्य स्वरूपम्। एवम् अथर्वण इति शब्दः, अथर्वण इति शब्दः वसन्तादिषु अपि पठ्यते। तेन अथर्वणा प्रोक्तः ग्रन्थः अथर्वणिकः इति भवति। उपचारात् अथर्वण इत्युच्यते। यदि अथर्वणा प्रोक्तः ग्रन्थः उपचारात् लाक्षणिकत्वात् अथर्वण इत्युक्ते तादर्थ्यं तदर्थे तादार्थे ताच्छब्दम् इति रीत्या अत्र अथर्वणा प्रोक्तः ग्रन्थः अत्र स्वयमेव अथर्वः उच्यते। तम अथर्वण ग्रन्थम् अधीते यः सः अथर्वणिकः इति उच्यते। अत्र अथर्वण शब्दात् अत्र ठक् प्रत्ययः जायते। तेन अथर्वणिकः इति प्रयोगः भवति। ठकारस्य सानिकादेशः आदिवृद्धौ च सत्याम्। अत्रापि अत्र ठकि परे ठकः ठस्य इति सूत्रेण इक आदेशः भवति। तेन अत्रापि हस्तिन इति प्रकृति अथर्वण इति प्रकृतिभावे सति टेर् लोपः स्तम्भस्ति इत्यादि सूत्रेण न भवति। एवं जिह्माशीन इति शुभ्रादिषु पठ्यते। तत्र णे प्रत्ययः भवति। तो णे परतः या प्रकृतिः अत्र वर्तते जिह्म्यासीन इति, तस्यैव अत्र निपातनं भवति। अग्रे तावत् एतद् विषये अपरमपि चिन्तनीयं। किं जिह्मासीन जैम्यासीनेय इति भवति। जिह्मासीनेतर शुभादिगणे पाठः। तस्य णे परतः प्रकृतिभावः निपातयति। तत्र ण्या प्रत्ययः भवति। प्रकृतिभावादि वृद्धिश्च निपात्यते। जैमासीनः अपत्यं जैमासीनेयः। एवं अत्र विचारः जातः। अग्रे तावत् वासिनः अपत्यम् इति विग्रहे उदीचां वृद्धादगोत्रात् इति सूत्रात् प्रिय प्रत्ययः अत्र प्रकृतिभावः भवति अनेन सूत्रेण। तेन वसिन शब्दात् अत्र अपत्यार्थे फीय प्रत्यय कृते उदीचां वृद्धादगोत्रात् इत्यत्र फी प्रत्ययः भवति। प्रकृतिभावे सति
आदिवृद्धौ सत्याम आयन इत्यादि च आदेशे वासिनायनिः इति प्रयोगः जायते। एवं भ्रूण हन धीवन इत्येतयोः शै अत्र शै प्रत्यय परे अत्र तकारादेशः निपात्यते ते भ्रूण हृत धीवत इति जायते। तेन भ्रूणखनः भावः एवं अत्र शे प्रत्ययः यदा भवति तदा भ्रूणहन शब्दात् धीवन शब्दात् तकारान्तादेशः जायते। तेन भ्रूणहत धीवत इति भवति। भ्रूणहत भ्रूणघनः भावः इति विग्रहे अत्र यदा शे प्रत्ययः भवति भ्रूणहनस्य आदिवृद्धौ च सत्याम् अत्र यसित्येति सूत्रेण तघटकस्य अकारस्य लोपे कृते सति भ्रूणहत्यम् इति जायते। अथवा अत्र तकारः हल वर्तते अतः लोपस्य आवश्यकता नास्ति, सम्मेलने कृते भ्रूणहत्यम् भवति। एवमेव धीम्नः भावः अत्र धीवन शब्दः धीवन भावः धीम्नः भावः इति विग्रहे अत्र शे प्रत्ययः अथ च शे प्रत्यय परे एव अत्र कार्यमेत सिद्ध्यति। अग्रे अत्र उच्यते एतस्मिन् विषये यत् अत्र तकारादेशः कथं स्यात् तदा उच्यते हनस्थो चिण्डलोः इति यत् तत्त्वं तद्धातु प्रत्यये एव अर्थात् कश्चन वदति अत्र हन धातुः वर्तते हन धातोः नकारस्य तकारादेशः हनस्थो चिण्डलो इति सूत्रेण स्यात्। अत्र णित् प्रत्ययः परे तु भवत्येव तदा उच्यते तस्य प्रवृत्तिः तदैव भवति यदा धातुम् उद्दिश्य प्रत्ययस्य विधानं भवेत् यथा भ्रूणघ्नः अन्यत्र न भवति वार्त्रघ्नः इत्यत्र न भवति भ्रूणघ्नः वार्त्रघ्नः इत्यत्र न भवति अतो भ्रूणहत्ये अत्र तकारः निपात्यते। एवं सारव शब्दः सारव इत्यत्र सरयु इत्येतस्य अणि परतः अयु शब्दस्य वकारादेशे च कृते सति अत्र सरयु इति शब्दः सिद्ध्यति। सरव्यां भवः सारवम् उदकम् इति तस्य तात्पर्यम्। अत्र यकारस्य लोपः भवति। ऐक्ष्वाकः स्वर सर्वनाम्ना एकश्रुत्या पठ्यते अत्र ऐक्ष्वाक शब्दः ततः अयम् आद्युदात्तः अन्तोदात्तश्च निपात्यते। इक्ष्वाकोरपत्यम् इति विग्रहे जनपद शब्दात् क्षत्रियादय इति सूत्रेण अत्र अय प्रत्यय कृते सति उकार लोपः अत्र निपातनात् भवति। तेन ऐक्ष्वाकु इति तस्य रूपं जायते। ऐक्ष्वाक क्षमताम् ऐक्ष्वाक इति अय प्रत्यय कृते आदिवृद्धौ सत्यम्। इक्ष्वाकुषु जनपदेषु भवः यदा एवं भूतः विग्रहः तर्हि कोपधादाण् इति सूत्रेण अत्र अण् प्रत्ययः भवति। तेन ऐक्ष्वाकः इति रूपं सिद्ध्यति। मैत्रेय इत्यत्र कथं सिद्ध्यति मित्रयु शब्दः वृष्ट्यादिगणे पठितः वर्तते। अत्र ढय प्रत्ययः भवति ढकारस्य ए इति आदेशः भवति। यादेः इयापवादः यु शब्दः अत्र निपात्यते। यादि शब्दस्य इयादेशापवादः यु शब्दः निपात्यते। तेन मित्रयोः रपत्यं मैत्रेयः इति रूपं शब्दः। अत्र प्रश्नः भवति अथ किमर्थं मित्रयु शब्दः विदादिषु एव न पठ्यते। विदादिषु गणे अत्र मित्रयु शब्द कथं न पठितः। तदा उच्यते तत्र ऐ कृते यादेरिति यादेशेनैव सिद्धम्। ऐ प्रत्यय कृते सति यादेः इति यादेशेनैव सिद्धं स्यात्। एवञ्च यु लोपार्थं निपातनं न कर्तव्यं भवति इत्यर्थः। युलोपार्थम् अत्र निपातनं न करणीयम्।
यस्कादिषु च बहुषु लुगर्थः पाठो न कर्तव्यः भवति मित्र एवं रूपेण अत्र अग्रे उच्यते अथ यत् अत्र किमर्थं मित्रयुः शब्दः विदादिशः पठेत् तत्र ऐ कृते यादेरिति यादेशेनैव सिद्ध्यते एवं च यु लोपार्थं निपातनं न कर्तव्यं भवति यस्कादिषु च बहुषु लुगर्थः पाठो तत्रापि न कर्तव्यः मित्रयव इत्यत्र ऐ इत्येव लुकः सिद्धत्वात् उच्यते नैतदस्ति एतत् कथनम् उचितं नास्ति कथमिति मित्रयूणां संघः यदा एवं भूतः विग्रहः क्रियते तदा गोत्रचरणात् भूयम् इति बाधित्वा अत्र ढक् प्रत्ययः तत्र मूय प्रत्ययः भवति तेन मैत्रेयकः इति रूपं सिद्ध्यति संघे इत्यत्र एवं प्रयोगः संघांक लक्षणे स्वयस्त्रियाम् इति सूत्रे तत्र अण् प्राप्नोति हिरण्मयम् हिरण्यस्य विकारः इति हिरण्मयम् अत्र यान्तभागस्य लोपः निपात्यते तेन हिरण्मय अत्र हिरण्यस्य विकारः हिरण्मयः इति एवं सिद्ध्यति एवं एतत् सूत्र विषये अत्र भूयान् विचारः कृतः वर्तते भाष्ये तावत् एतत् सूत्रं वयं विचारयामः भाष्यकारः किं वदति भाष्यकारः कथयति भ्रूणहत् इति शब्दः कथं स्यात् यतोहि भ्रूणहन् इति शब्दात् भ्रूणं हन्त् इति भ्रूणहन् अत्र किप् प्रत्ययः सर्वापहर लोपः जायते भ्रूणहन् इति अत्र अनेन तकारादेशे भ्रूणहत् इति भवति शे प्रत्यये अथ च अत्र आदौ वृद्धिस्य भ्रूणहत्य इति भवति भ्रूणहत्य इति किं निपात्यते अर्थात् कस्य निपातनं भवति तदा उच्यते यकारादौ तदिति परे तकारादेशः तकारान्तादेशः निपात्यते तेन भ्रूणहन् इत्यस्थाने भ्रूणहत् इति भवति अग्रे तावत् उच्यते भ्रूणहत्ये तत्त्वनिपातनानर्थक्यं सामान्येन कृतत्वात् अर्थात् भ्रूणहन् इति शब्दे तत्तकारादेशस्य निपातनं भवता न करणीयम् तदा उच्यते एतस् विषये यत् भ्रूणहत्ये तत्त्वनिपातनम् अनर्थकम् भ्रूणहत्य इत्यत्र तकारस्य निपातनं तत् अनर्थकं वर्तते किं कारणं सामान्येन कृतत्वात् अर्थात् सामान्यं सूत्रं वर्तते तत्र हन् घटकस्य नकारस्य स्थाने यः तकारादेशं विदधाति किं च सूत्रम् अनस्तो चिणलो इति सूत्रं वर्तते अत्र शै परतः न स्पद्यते सुरटिलुकं बाधित्वा अनस्तो चिणलो इति सूत्रेण अत्र तकारादेशः स्यात् तदा उच्यते एवं न ज्ञापकं तथते तत्त्वप्रतिषेधस्य एवं सिद्धेपि यत् आचार प्रवृत्ति तत्र सूत्रं कथितं वर्तते तेन आचार प्रवृत्ति ज्ञापयति यत् तद्धिते प्रत्यये परे हनः नकारस्य तत्त्वं न भवति प्रश्नः भवति किम् एतस्य ज्ञापने प्रयोजनम् उच्यते श्रवणघनः वार्त्रघनः इत्यत्र तत्त्वं न भवति इत्येवं दुःखं स्वरूपम् अग्रे तावत् पुनः कथ्यते ऐक्ष्वाकस्य स्वरभेदात् निपातनं पृथक्त्वेन ऐक्ष्वाकस्य स्वरभेदात् निपातनं पृथक्त्वेन कर्तव्यम् ऐक्ष्वाकः ऐक्ष्वाकः अर्थात् प्रथमः यः ऐक्ष्वाकः शब्दः सः तावत् अत्र आद्युदात्तः अपरश्च अथ आद्युदात्तः वर्तते तदनन्तरं वाग् हकार घटकः अकारोपि अनुदात्तः क घटकः अकारोपि अनुदात्तः तेन अत्र ऐक्ष्वाक इत्यत्र अत्र आदिः ऐकारः उदात्तः भवति तस्मात् परः वाग् घटकः अकारः यः अनुदात्तः उदात्तादनुदात्तः स्वरितैः सूत्रेण स्वरितः भवति अथ च ककार घटकः यः अकारः सः तत्र एकश्रुतिः भवति द्वितीयः यः ऐक्ष्वाक शब्दः यद्यपि आद्युदात्तः वर्तते
किन्तु क्षघटकः यः अकारः सः तत्र अनुदात्तः भवति, तस्मात् परः कघटकः अकारः स्वरितः भवति। अत्र अतएव अत्र कैयटः कथयति इक्ष्वाकोः अपत्यम् इति जनपद शब्दात् अञ् प्रत्ययः भवति, उकार लोपे कृते अत्र निपातनं जायते। नित्यत्वात् आद्युदात्तत्वम् इक्ष्वाकुषु वर्तते, तेन जातः इत्यर्थे यदा अण् प्रत्ययः भवति तदा ओर् देशे ठञ् इति ठञ् प्रत्यये प्राप्ते तं परत्वात् बाधित्य जनपदमध्योश्च इति सूत्रेण अवृद्धादपि बहुवचन विषयत्वात् अत्र वुञ् प्रत्ययस्य प्राप्ति भवति, तं प्रतिपाद्य को प्रधाति सूत्रेण अण् प्रत्ययः। तेन अत्र किं जायते यत् अत्र भिन्न स्वरता भवति, अण् इत्यत्र भिन्न स्वरता, अञ् इत्यत्र भिन्न स्वरता। अञ् इत्यत्र नित्यादि नित्यम् इति सूत्रेण इक्ष्वाक् शब्दः आद्युदात्तः भवति, अन्ये अनुदात्तः भवन्ति। किन्तु यदा अण् प्रत्ययः क्रियते तो अण् प्रत्यये कृते सति किं भवति, तत्र अन्तोदात्तता भवति, अन्तोदात्तः भवति अण् प्रत्यये कृते सति। तत्र भिन्न स्वरयोः एकस्मिन् निपात्यमाने अपरस्य संग्रहात् उभयमपि निपात्यः, उभयोः अत्र निपातनं भवति तात्पर्यं वर्तते। अर्थात् अणन्तस्यापि अयन्तस्यापि, अयन्तः शब्दः आद्युदात्तः, अणन्तः शब्दः अन्तोदात्तः भवति। उच्यते एकश्रुति निर्देशः सिद्धम्, एकश्रुति स्वर सर्वनाम यथा नपुंसकम लिंगव यथा नपुंसकम लिंग सर्वनाम स्वर भेद प्रत्यस्तमयेन निपातनम अत्र क्रियते, तेन सर्वस्वर लौकिक प्रयोग संग्रहार्थम इदम एतद् वर्तते। यथा नपुंसक लिंग सामान्य नपुंसकम भवति, तेन भी सामान्य सामान्येन एकश्रुति भवति। सामान्ये स्थितौ आविर्भवति रोह भाव, स्थिति विशेषाणाम अंतर्भाव तत्र जायते। अग्रे तावत् मैत्रेय शब्द विषये चर्चा भवति। मैत्रेय इति शब्दस्य निपातनं कथं भवति तदा उच्यते अथ मैत्रेय किं निपात्यते, मैत्रेये यादिलोप निपातनं। मैत्रेय इति शब्दात् ढय प्रत्ययः, अत्र यः मैत्रेय घटकः यः यकारः तस्य लोपः भवति, यलोपः निपात्यते। तो एवं अत्र कैयटः अपि कथयति मित्रयोः, मित्र शब्दात् तत्र ढय प्रत्ययः, मित्रयोः अपत्यम् इति रीत्या दृष्ट्यादिभ्यः इति सूत्रेण ढय प्रत्ययः। मित्रयु ए इति भवति, ओर् गुणः इति गुणः जायते प्राप्तः भवति, तो तत्र गुणाबाधात् ढे लोपो अकद्रवाः इति इत्यस्य प्राप्तिर्भवति। तं प्रवाद्य केक मित्रयु इति यादेः इयादेशः भवति, लोपो च निपात्यतेन मित्रयुः इति भवति। तस्य तल्लोपस्य असिद्धत्वात् यस्य इति लोपाभावात् अतएव गुणे पर रूपे च कृते करे कृते सति मैत्रेय इति शब्दः सिद्ध्यति। अर्थात् मैत्रेयी शब्दः वस्तुतः टिलोपः भवति, मित्र इति मित्रयो, तेन एतस्य सिद्धिर् जायते। इत्थं पुनः पश्यन्तु तावत् मित्रयोः अपत्यम् इति विग्रहे दृष्टादिभ्यः इति सूत्रेण ढय प्रत्ययः, ढय इत्यस्थाने य इति मित्रयु इति भवति। तेन ओर् गुणः इति गुणापवादः अत्र ढे लोपे अकद्रवा इति लोपे प्राप्ते केक मित्रयु इति यादेः इयादेशे प्राप्ते अत्र लोपः निपात्यते, तत्र मित्र यु इति भागस्य लोपः भवति। अनन्तरम् अत्र आदिवृद्धौ सत्यां मैत्रेयः इति रूपं सिद्ध्यति, अथवा ए इति रूपं भवति मैत्र एय। अत्र त्रा घटकस्य अकारस्य लोपः यदा न भवति यस्य इति सूत्रेण, तदा तु गुण इति सूत्रेण पररूपं जायते, तेन मैत्रेयः इति सिद्ध्यति। इत्थम् अत्र विचारः समागतः। अग्रे तावत् उच्यते इदं मित्रयु शब्दस्य चतुर्ग्रहणं क्रियते, गृष्ट्यादिषु प्रत्यय विध्यर्थं पाठः क्रियते,
द्वितीयेऽध्याये यस्कादिषु लुगर्थम क्रियते सप्तमेऽध्याये यादेशार्थम इदम चतुर्थम यादिलोपार्थम। अर्थात मित्रयु शब्दस्य बहुत्र पाठ है। तत्र मित्रयु शब्दस्य चतुर्षु स्तरेषु ग्रहणं वर्तते, चतुर्ग्रहणं क्रियते। पूर्वं कुत्र वर्तते? गृष्ट्यादिषु। तत्र किमर्थं वर्तते पाठः? प्रत्ययविध्यर्थं, प्रत्ययविधानार्थं, ढयं प्रत्ययविधानार्थं तत्र पाठः क्रियते इति। एवमेव द्वितीयाध्याये यस्कादिषु एतस्य पाठः भवति। किमर्थं? लुगर्थं। तत्र अन्त्यभागस्य लोपः भवति। सप्तमे अध्याये क्रियते। किमर्थं? ईयादेशार्थं, ईय इति आदेशार्थं क्रियते। तो इदं चतुर्थम यादिलोपार्थम एतद् वर्तते। द्विर्ग्रहण तदा उच्यते द्विर्ग्रहणं शक्यं कर्तुम्। अर्थात् गृष्ट्यादिषु यः पाठः, यस्कादिषु पाठः तस्य ग्रहणं न करणीयम्। कथं? विदादिषु तत्र ई प्रत्ययविध्यर्थम् अत्र पाठः करणीयः। तदा उच्यते तत्र नैव अर्थः लुका नापि यादिलोपेन। तदा उच्यते न तु लुका तत्र लुका विधानार्थम अत्र एतस्य प्रयोजनं नास्ति। एवं यादिलोपेन अत्र विधानमपि तत्र नास्ति। यादेशेनैव श्रवणं सिद्ध्यति इति भाष्यकारः कथितवान्। तदा उच्यते एतत्तु न भवितुमर्हति, नैवं शक्यम्। एहि मैत्रेयकः संघः तत्र प्रयोगः भवति। मैत्रेयः इति प्रयोगः नास्ति, मैत्रेयकः संघः। संघांक लक्षणेष्वञ्यामण् इत्यनेन अणः प्रसक्तिः अत्र स्यात् इति तत्र कल्पितम्। एवं रूपेण अत्र यत् पूर्वं समाधानं जातं तदेव वरं वर्तते। अग्रे तावत् हिरण्मय शब्द विषये उच्यते। हिरण्मय शब्दे क्यों निपात्यते? तदा उच्यते हिरण्मय शब्दे अपि यलोप, हिरण्य इति शब्दः वर्तते। तेन मैट् प्रत्यय कृते सति य इत्यस्य लोपः भवति, तेन हिरण्मय इति भवति। हिरण्मये यलोपो निपात्यते, हिरण्मयं कलशं बिभर्षि। एवं रूपेण तत्र प्रयोगः जायते। हिरण्यये छन्दसि मलोपवचनात्। तत्र हिरण्य शब्दात् यदा मयट् प्रत्ययः भवति तो मयटः मकारस्य लोपः भवति, न तु हिरण्यघटकस्य यकारस्य लोपः। छन्दसि इति उच्यते। तेन हिरण्यये छन्दसि मलोपः निपात्यते, हिरण्ययी नौरभवत्, हिरण्ययाः पन्थानः आसन्, हिरण्ययम् आसनम्। एवं रूपेण तत्र प्रयोगः कृतः वर्तन्ते। तो इत्थम् एतस्मिन् तत्र सूत्रे एतेषां समेषामपि निपातनात् तत्र यानि यानि कारण्यानि दण्डिनायन प्रभृतिषु हिरण्मय इत्यावत् निपातनात् यत् यत् कार्यं भवति तत्तत् कार्यस्य तस्य कार्यस्य निर्देशनं भगवता भाष्यकारेण सम्यक्तया विहितम्। एवं अद्यतनस्य विचारस्य अथ च एतस्य अध्यायस्य पूर्णता सम्पद्यते। अत्र विरम्यते च। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्। अत्र दिनत्रयस्य अत्र अवकाशः स्यात्। अनन्तरं तत्र पाठः सप्तमाध्यायस्य भवेत्। सर्वेभ्यो नमः।